प्रत्याज तपत्याज नम काट्याज च नीप्याज नम सूद्याय सरस्याज नमो नाध्याज वैशंताज नम कूप्याज च वट्याज नमो वर्षाज वर्षाज नमो मेघ्याज विद्युत्याज नम इंद्रियाज च तप्याज नमो वात्याज रेश्म्याज नमो वास्तव्याज वास्तुपाज च हरोम हर हर नम सोमाज च रुद्राज च नमस्ताम्राज च अरुणाज नम शृंगाज च पशुपतये च नम उग्राज च भीमाज च नमग्रे वदाज च दूरे वदाज च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो ऋकेशेभ्य नमस्ताराज च नमः शम्भवे च मयो भवे च नमः शङ्कराज च मयस्कराज च नमः शिवाज च शिवतराज च ओम नमस्तेऽर्थ्याज च कूल्याज च नमः पार्याज च वार्याज च अमृतरणाजोत्तरणाज च नमातार्याज च लाद्याज च नमः शिष्पाज च फेन्याज च नमः सिगत्याज च प्रवाक्ष्याज च नमः हिरण्याज च प्रपद्याज च किगंशिलाज च क्षेनाज च नमः कवर्धने पुलस्तये च नमो गोष्ठाज च गुरुक्ष्याज च नमः स्थल्व्याज च गेक्ष्याज च नमः काठ्याज च वरेष्ठाज च नमः हृदयाज च निवेश्वाज च पागंसव्याज च रजस्काज च नमः शुष्काज च हरित्याज च नमो लोप्याज चोलप्याज च नमः ऊर्म्याज च सूर्म्याज च नमः पर्णाज च पर्णशद्याज च पकुरमानाज च विघ्नते च अखिलते च प्रखिलते च नमो वगिरिकेभ्यो देवानागमृतेभ्यो नमो विक्षिणकेभ्यो नमो विचन्दतकेभ्यो नमः निरतेभ्यो नमामीवतकेभ्यः द्रापे अन्तसस्पते दरिद्रं नीललोहितां येषां पुरुषाणां येषां पशूनां भेर्मारोमो येषां किञ्चनाममतो याते रुद्रशिवा तनु शिवा विश्वाह भेषते शिवा रुद्रस्य भेषते तया नो मृजीवसे इमाकं रुद्राय तपसे कवर्दिने क्षेद्वीराय प्रवरामहेमतं यतान श्रवते चतुष्पदे विश्वं विष्टङ्ग्रामे अस्मन्ननातुरं मृडानो रुद्रो तनोमयस्कृतक्षेद्वीराय नमसा विधेमते यच्छञ्चजोश्चमनुराय देवतदश्यामतवरुद्रप्रणीतौ मानो महन्तपतमान अर्भकं मानभुक्षिन्तमानभुक्षितं वधे पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मानाशुमानो घोषमानो अश्वे शरीरिष ईरान्मानो रुद्रभावितरश्मन्तो नमसा विधेमते आरात्ते गोघ्नवतपोरसग्ने क्षेद्वीराज सुमनमस्मे ते यस्तु रक्षा च नो अतिशदेव ब्रूष्यताश्चर्मयच्चद्विभरः सुरेतुरङ्कर्तं सामृकर्णपीतमोहपत्नमग्रं मृडाचरित्रेर्दस्सवानो मन्यन्ते यस्मन्नीबन्धुसेनाः परिणो रुद्रस्य हेतरन्व्यक्तदुर्मतरघायो अवस्थिरामद्ममीडवस्तोकाय तनयाय मुडय मीडुष्टमशमतमस्समोसमना भव परमे वृक्षमायतं निधातं गुरुत्वसानमातर्मणाकं विप्रदागहि विकिरीत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रमेत्तोरित सहस्राणि सहस्राभावो सवेतयः तासामीशानो भगवः प्राचीना मुखाकृति सहस्राणि सहस्रजो ये रुद्रादिभूम्यां तेषाकं सहस्रजोतनैव तन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भव अदि नीलग्रीवाशितिकण्ठा शर्वताक्षमाचराः नीलग्रीवाशितिकण्ठा दिवकं रुद्रापश्रिताः ये वृक्षे स्वस्पिञ्जरा नीलग्रीवो विलोहिता ये भूतानामधिपतयो विशिखादकवर्तिनः यन्नेच विद्यन्ते पात्रे विवितो जनानो ये पदाम्बुरक्षन्त इलावृतायुब्धः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिनः ये एतावन्तश्च भूजागं सत्सदृशो रुद्रावतस्तरे तेषागं सहस्रयोतनैव तन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषां नम्बातो मिषवस्तेभ्यो दिश प्राचीर्दश दक्षिणादिश प्रतीचेर्दिशेभ्यो वृन्तेष्मो देष्टुं जम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनार्मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नं योऽप्सु सतीशो रुद्रो शापनानिवेश तस्मै रुद्राय नमो वस्तु एते सहस्रं मृत्यो मर्त्याय हन्तवे तां यज्ञस्तमामृतवे स्वाहा मृतवे स्वाहा प्राणानां ग्रन्थिरसो रुद्रो मा विशान्तकः तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् अग्ना विष्णु तदोतदेमा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतं वाजश्चमे व्रजवश्चमे प्रयतिश्चमे प्रसिद्धिश्चमे धीतिश्चमे क्रतुश्चमे सुरश्चमे श्लोकश्चमे श्रावश्चमे ज्योतिश्चमे शुभश्चमे प्राणश्चमे पानश्चमे व्यानश्चमे सुश्चमे
चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुञ्च मे श्रोत्रञ्च मे दक्षञ्च मे बलञ्च मे भोजश्च मे सहस्र मे आजुश्च मे जरा च मे आत्मा च मे